परमेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सच्चिदानन्दः सद्गुरुः साईनाथाय प्रदक्षिणे नियोगः अर्चनीयः स्नानः समर्पयामि। अतः पयः स्नानं हरि ओं पयः पृथिव्यां पयो खदिशो पयो दिगन्तरिक्षे पयोधाः वयस्पतिः प्रदिशः दधिस्नानम् ॐ दधिकारणकारिकं विष्णोरस्य वाचीनः सुरोभिनः मुखकरप्रणयायं सितारिकत्तः ॐ भूर्भुवः श्री साईनाथाय नमः। दधिस्नानः समर्पयामि दधिस्नानं ते शुद्धो स्नानं समर्पयामि शुद्धोदकस्नातेयाचमन्यः समर्पयामि। घृतः स्नानम् ॐ घृतं घृतपावानः पिबतः वंसा पावानः पिबतान्तरिक्षः विरसि स्वाहा। ॐ भूर्भुवः श्री साईनाथाय नमः। अर्चनीयः घृतः स्नानं समर्पयामि घृतः स्नानं ते शुद्धोदकस्नानं समर्पयामि। मधुस्नानम् ॐ मधुवातारुतायते मधुक्यरन्ति